ओम विश्वानि देव सवितरदुरितानि परासुव यद्भद्रं तन्न आसुव। सर्वेभ्यः नमस्कारः। अस्माकम् अद्यतनीयं विषयः भवति यत् राष्ट्रीयभावनायां सद्गति। नाम अस्माकं या भावना अस्ति सा भावना राष्ट्रीयत्वेन स्यात्, राष्ट्रविषयिणी स्यात्। राष्ट्रविषयिणी अर्थात देशविषयिणी, राज्यविषयिणी, प्रान्तविषयिणी, राज्य तथा तत् राष्ट्रविषयिणी या भावना वर्तते सा भावना राष्ट्रीयभावना इति उच्यते। तया भावनया किं वा अस्माकं राष्ट्रस्य सद्गतिः भवितुमर्हति वा इति प्रश्नः जायते। तर्हि अवश्यमेव भवितुमर्हति। अस्माकं यदि सात्विकी भावना वर्तते चेत् राष्ट्रस्य प्रति सात्विकाः विचाराः आगमिष्यन्ति। तैः विचारैः अस्माकं यत्किमपि अथवा या कापि क्रिया क्रियते सा क्रिया सात्विकी स्यात्। सात्विकी क्रियाकरणेन राष्ट्रस्य सद्गतिः एव भवति, अत्र न संशयः। परञ्च सर्वेषां मनसि कथं राष्ट्रीय एव भावना स्यात् इति प्रश्नः जायते। तर्हि उच्यते अनादिनिधना नित्या वागुसृष्टा स्वयंभुवा आदौ वेदमयी दिव्या यतः सर्वा प्रवर्तय। अस्माकं या राष्ट्रीय भावना अस्ति, अस्माकं या भावना अस्ति सा भावना राष्ट्रीय भावना स्यात् इति अस्माकं सद्ग्रन्थाः एव बोधयन्ति। यथा यजुर्वेदे अपि कश्चन मन्त्रः वर्तते, ओम आ ब्राह्मण ब्राह्मणो ब्रह्मवर्चसी जायताम आ राष्ट्रे इत्यादि रूपेण दीर्घतमम् अयं मन्त्रः वर्तते। चेत् अस्मिन् मन्त्रे ये राष्ट्रे निवसन्ति तेषां कृते कामना कृता वर्तते। तथा च ये राष्ट्रे निवसन्तः जनाः प्राणिनः सन्ति तेषां कीदृशी भावना राष्ट्रस्य प्रति स्यात् तदपि यत्र उक्तं वर्तते। तदर्थम् अस्माकं या सात्विकी भावना वर्तते, सात्विकी भावना भवति राजसिकी भावना, तामसिकी भावना, भावनापि तिस्राः भवन्ति। चेत् सात्विकी एव भावनया सद्गतिः भवितुमर्हति, अन्यथा नैव। वर्तमाने वयं पश्यामः, अद्यत्वे एव नाम गतदिनद्वयेभ्यः प्राक् बाङ्ग्लादेशस्य का स्थितिः वर्तते। यस्य वृक्षस्य मूलं सम्यक् न भवति चेत् तस्य वृक्षस्य विनाशे समयोपि अधिकः न जायते। फलानि पतन्ति तदपि अपक्वा, पत्राणि पतन्ति। अर्थात् वृक्षरूपस्य राष्ट्रस्य प्रधानमन्त्रित्वेन मूलस्य झटिति एव विनाशः जायते, झटिति एव विनाशः जायते। यथा राष्ट्रे प्रधानमन्त्री सम्यक् भवति तेनैव मुख्यमन्त्री इत्यादयः सम्यक् भवन्ति। तथा च मुख्यमन्त्री सम्यक् अस्ति चेत् प्रान्तमन्त्री अर्थात् जनपदेषु ये मन्त्रिणः भवन्ति, यदि तेषां विचाराः सम्यक् सन्ति चेत् मनुष्याणां विचाराः अवश्यमेव सम्यक् भविष्यन्ति। यदि तत्र प्रधानमन्त्रिणी एव तामसिकी भावना वर्तते, मलिना भावना वर्तते चेत् तादृशी एव कार्याणि, तादृशी एव क्रिया सा करिष्यति, तेन राष्ट्रस्य अचिरादेव विनाशः भवितुमर्हति। अधुना बाङ्ग्लादेशे वयं पश्यामः चेत् तस्य राष्ट्रस्य प्रधानमन्त्रिणः या अस्ति तस्याः कीदृशी स्थितिः वर्तते, सा पलायनं कृतवती भारतदेशं प्रति। अनन्तरं तत्र जनाः हिन्दवः सन्ति, तेषां मरणं कृतं जनैः,
दुर्गाः सन्ति, देवालयाः सन्ति, तेषामपि भग्नादिकं कृतं तैः तत्र यवनजनैः चेत् अनेन किं भावः जायते, तेषां भावना, तेषां राष्ट्रीयभावना या अस्ति सा सात्विकी भावना न वर्तते, मलिना भावना वर्तते। इत्यस्मात् कारणात् तस्य देशस्य एतादृशी स्थितिः जाताः जनैः कृताः। अस्माकं प्राचीनकाले अनेकप्रकाराः ग्रन्थाः अभवन्। तेषु ग्रन्थेषु एकमेव लक्ष्यं भवति। किं लक्ष्यं भवति चेत् रामादिवत् वर्तितव्यं, न तु रावणादिवत्। अष्टादशपुराणानामपि अयमेव आशयः अस्ति। परोपकारः कुर्मः चेत् पुण्यं वर्धति, अपकारः कुर्मः चेत् पापं भवति। चेत् सर्वेषां ग्रन्थानाम् अयमेव आशयः वर्तते चेत् अस्माकं मनुष्याणां किमर्थं सात्विकी, किमर्थं तादृशी भावना न वर्तते चेत् कलियुगः वर्तते। यः अपरः यथा करोति तथैव अन्येपि व्यवहरन्ति। अतः एवं वक्तुं शक्नोमि यत् अस्माकं प्राणिनां या भावना अस्ति सा सात्विकी भावना अस्ति चेत् अस्माकं राष्ट्रीयभावना, राष्ट्रस्य प्रति या भावना अस्ति सा सात्विकी वर्तते चेत् अस्माकं राष्ट्रस्य अवश्यमेव सद्गतिः भवितुमर्हति, नत्र संशयः। प्राचीनकाले तु ऋषिभिः उच्यते यत् इदं राष्ट्राय इदन्न ममः, नाम राष्ट्रस्य प्रति आहुतिः दीयते स्म। परञ्च अद्यत्वे किं वा राष्ट्रस्य प्रति आहुतिः भवन्तः त्यजन्तु, स्वपरिवारस्य कृते अपि शुभकामनाः न इच्छन्ति जनाः, स्वभ्रातरं न द्रष्टुम् इच्छन्ति। यदि सा आगच्छति चेत् ईर्ष्याद्वेषभावनाः भवति। अस्माकं वेदे उक्तमस्ति यत् यो अस्मान् द्वेष्टियं वयं द्विष्मस्तम्भो जम्बे दद्मः। अस्माकं वेदे राष्ट्रस्य प्रति एव, राष्ट्रा एव भावना तत्र उक्ता वर्तते। यदि राष्ट्रं सम्यक् अस्ति ततः पूर्वम् अस्माकं भावनाः, अस्माकं क्रियाः, अस्माकं विचाराः सम्यक् भवन्ति चेत् अस्माकं राष्ट्रस्य विकासः सर्वोन्नतया भवितुम् अर्हति। अतः उच्यते भारतीय संस्कृते आधारः, भारते संस्कृतिः या वर्तते तस्याः आधारः संस्कृतमेव वर्तते चेत् अस्याः संस्कृतस्य वर्धनेन अस्माकं संस्कृत्याः वर्धनं स्वयमेव भवति। तथा च अनेकानि उदाहरणानि अस्माकं संस्कृतवाङ्मये भवन्ति यत् राष्ट्रस्य प्रति भावनया कथं सद्गतिः राष्ट्रस्य भवति। यदि अस्माकं भावना सम्यक् भवति चेत् न केवलं राष्ट्रस्य सद्गतिः भवितुमर्हति, अपि तु अस्माकं यद् देहः वर्तते, अस्माकं यद् जीवनम् अस्ति तस्योपि उद्धारः भवितुमर्हति। मोक्षं वयं प्राप्तुं शक्नुमः। अस्माकं लक्ष्यमेव तदेव अस्ति, अस्माकं मुख्यध्येयं तदेव अस्ति। सद्गतिः, सम्यक् गतिः वयं यदि इच्छामः चेत् अस्माकं सर्वादौ भावना मलिना न स्यात्, भावना सम्यक् स्यात्। तेनैव कारणेन अस्माकम् अवश्यमेव स्वगृहस्य, स्वमण्डलस्य, स्वजनपदस्य, स्वप्रान्तस्य, स्वराष्ट्रस्य, अनन्तरं सम्पूर्णविश्वस्य अपि सद्गतिः भवितुमर्हति। कृण्वन्तो विश्वमार्यम् इति ऋग्वेदे उक्तमस्ति। सम्पूर्णं विश्वम् आर्यं नाम श्रेष्ठं वयं कर्तुं शक्नुमः। केवलम् एकमेव साधनं वर्तते। यदि अस्माकं क्रियाः, अस्माकं भावनाः सम्यक् भवन्ति, मलरहिताः भवन्ति चेत् इति उक्त्वा विरमामि अहं। धन्यवादः।